अभिवादये, अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ताप्रसारणे। अथ प्रमुखाः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य संसदः सदनयोः संयुक्तोपवेशनं सम्बोधयेत्। प्रशासनस्य नीतिः, कार्ययोजनाः च देशस्य समक्षम् उपस्थापयेत् असौ। महाराष्ट्रे अद्य प्रभृते विधानसभायाः प्रावृट् सत्रस्य समारम्भः। जुलै मासस्य 12 दिनाङ्कं यावत् प्रवर्तमाने सत्रे राज्यस्य अर्थसङ्कल्पपत्रं कदाचित् श्वः प्रस्तुतं भवेत्। विद्यमान विधानसभायाः एतत् हि अन्तिमं सत्रम्। राजधानी दिल्ली जलसङ्कटं सततं सम्मुखीकरोति। सामान्यजनाः यत्र त्रस्ताः सन्ति तत्रैव शासने पक्ष विपक्षयोः आरोप प्रत्यारोपक्रमः प्रवर्तमानः। देशस्य पश्चिमतटवर्ती क्षेत्रेषु आगामिषु 3-4 दिनेषु तीव्रवृष्टेः अस्ति सम्भावना। अद्य आरभ्य जून मासस्य 30 दिनाङ्कं यावत् पूर्वोत्तरभारते अपि अतिवृष्टेः अनुमानम्। अथ क्रीडावार्तासु। अन्ताराष्ट्रिय क्रिकेट् परिषदः 20x20 विश्वचषक प्रतियोगितायाम् उपान्त्यचक्रीया क्रीडा अस्ति आरब्धा। अफगानिस्तानदलं तावत् क्रीडाङ्गणे दक्षिणाफ्रिकादलेन स्पर्धते। सायंकाले च समारभेत भारत-इंग्लैण्ड् दलयोः क्रीडा। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य संसदः द्वयोः अपि सदनयोः संयुक्तोपवेशनं सम्बोधयेत्। स्वीयेन अभिभाषणेन राष्ट्रपतिः प्रशासनस्य कार्यक्रमाणां नीतीनां च क्रमान् देशस्य समक्षम् उपस्थापयेत्। सहैव अभिभाषणे प्रशासनेन कृतानां महत्त्वाधायि कार्याणाम् अपि उल्लेखः भवेत्। अवधेयास्पदमस्ति यत् राष्ट्रपतेः अभिभाषणस्य अनन्तरं सदने धन्यवादप्रस्तावः भवेत्। एतस्मिन् च अवसरे सर्वदलानां पक्षतः राष्ट्रपतेः अभिभाषणे चर्चा अपि जायेत। ह्यः लोकसभायाः अध्यक्षः निर्वाचितः जातः। ओम बिड़ला इत्यसौ सदनं प्रति स्वपक्षतः धन्यवचांसि प्रकटितवान्। असौ अवदत् यत् सर्वेषां सहमतिपुरस्सरमेव सदनसञ्चालनं तदीया कार्यप्राथमिकता स्यात्। तेन इतोपि उक्तं यत् संसदि अभिव्यक्तिः भवेत्। नाम एतदाधृत्य कार्यरोधः न उत्पादनीयः, यतः संसदः वीथ्याः च मध्ये महान् भेदः भवति इति। कि संसद में विरोध और सड़क के विरोध में अंतर होना चाहिए। हमें जनता ने चुनकर भेजा है संसद के लिए, इसलिए मेरी अपेक्षा रहेगी कि हम विरोध के तरीके को संसद की मर्यादा के अनुरूप अपनाएं। पुनः मैं सभी मान्य सदस्यों का आभार व्यक्त करता हूं और विशेष रूप से आग्रह करता हूं कि लोकतंत्र और सदन के गौरव बढ़ाने के लिए आप सब सामूहिक प्रयास करेंगे। हमें लोक सेवा का जो अवसर दिया है उसका अधिकतम उपयोग करेंगे। मैं 18वीं लोकसभा के इस अंतरिम काल के सदन की कार्रवाई के सुचारू संचालन के लिए हमारे माननीय प्रोटेम स्पीकर श्री भर्तृहरि मेहताब जी, सभापति तालिका के सदस्य माननीय राधा मोहन सिंह जी एवं फंगन सिंह जी कुलस्ते का भी आभार व्यक्त करता हूं। ओम बिड़ला इत्येतस्य 18 लोकसभायाः अध्यक्षत्वेन निर्वाचिते सति तदीयम् अभिनन्दनं प्रधानमन्त्री नरेन्द्र मोदी विहितवान्। अमृतकालखण्डे ओम बिड़ला इत्यसौ द्वितीयवारं लोकसभाध्यक्षपदग्रहणात् परम् उक्तवान् यत् आगामिषु 5 वर्षेषु अहं यथा सामर्थ्यं लोकसभायां सर्वेषां मार्गदर्शनार्थं सिद्धः इति। एतस्मिन् क्रमे असौ गतलोकसभायाः स्वीयकार्यकालस्य अपि अनुभवं सर्वसमक्षं पुरस्कृतवान्, यत्र तदीये नेतृत्वे अभ्युपगतानां महत्त्वपूर्णानां विधेयकानां विषयः समाविष्टः आसीत्। ओम बिड़ला इत्यसौ एतस्याः लोकसभायाः नवाध्यक्षः बहुमतपरेण स्वरेण निर्वाचितः जातः। राष्ट्रियजनतान्त्रिकसङ्घटनस्य नेतृभिः तावत् तस्य अभिनन्दनं विहितम्। लोकसभा में जिस तरीके से पुनः आपको ये जिम्मेदारी मिली है
हम सबका सर 17वीं लोकसभा का एक अपना अनुभव है। ऐसे सांसद जो पहली बार चुनकर आए सर, उनको आपने प्रोत्साहित करने का काम किया। सर, इस बार मेरी पार्टी में भी महिलाओं और युवाओं की तादाद है। लोकसभाध्यक्षरूपेण चितस्य ओम बिड़ला इत्येतस्य अभिनन्दनं तावत् विपक्षिनेतृभिः अपि विहितम्। लोकसभायां सांसदानां शपथग्रहणक्रमे तेलङ्गानाराज्यस्य हैदराबादनगरतः सांसदरूपेण निर्वाचितः असदुद्दीन ओवैसी इत्येषः लोकसभायां शपथग्रहणक्रमे नूतनविवादस्थितिम् अजनयत्। वस्तुतः शपथग्रहणस्य अन्ते ओवैसी इत्येतेन पैलेस्टाइन् इत्यस्य समर्थने समुद्घोषः विहितः आसीत्। तावत् प्रशासनपक्षतः सांसदाः एतस्य तदीयाचरणस्य विरोधं विहितवन्तः। पश्चाच्च कार्यपालकः लोकसभाध्यक्षः तस्य कथनांशस्य अपसारणार्थं निर्दिष्टवान्। तावत् सामाजिकान्तर्जालमाध्यमेषु तदीयं कथनांशमेतं प्रति जनाः क्रोधं प्रकटयन्ति। परिदेवनया अनुसारेण तु एतस्मिन् विषये भारतस्य राष्ट्रपतिसमक्षम् असदुद्दीन ओवैसी इत्यस्य कथनांशमालक्ष्य तस्याः संसत्सदस्यतायाः एव निरसनाय उक्तमस्ति इति अवधेयम्। लोकसभा सदस्यत्वेन शपथग्रहणस्य प्रक्रिया तावत् गतदिनत्रये अनुसृता जाता। बहुभिः नेतृभिः अनेकभाषासु पदस्य गोपनीयतायाः च शपथवचनानि स्वीकृतानि। एतदर्थं संस्कृतभाषया अपि केचन नेतारः शपथं गृहीतवन्तः। अहं यह लोकसभाया अरुण चंद्र प्रकाश गोविल सदस्यत्वेन निर्वाचितः अस्मि ईश्वरस्य नाम्ना शपे यदहं विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारयिष्ये। अहं भारतस्य प्रभुताम् अखण्डतां चक्षुणां रक्षिष्यामि तथा यत्पदं ग्रहीतुम् अहम् उद्यतः अस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्ष्यामि। जय श्री राम, जय भारत। प्रताप चंद्र षडंगी लोकसभायाः सदस्यत्वेन निर्वाचितः निश्चयेन परमेश्वरस्य नाम्ना शपे यदहं विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठा च धारयिष्ये। यदहं भारतस्य संपूर्ण प्रभुत्व संपन्नताम् अखण्डतां च रक्षिष्यामि तथा यत्पदं ग्रहीतुम् अहम् उद्युतोऽस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्ष्यामि। एवमेव केन्द्रीयराज्यमन्त्रिद्वयस्य अथ अन्येषां संस्कृतं शपथवचनमपि इह समीकृत्य शृणुमः। अहं श्रीपाद यशो नाइक, दुर्गादास उइके, सतपाल ब्रह्मचारी, कृष्ण प्रसाद तेन्नेटिहा, चिंतामणि महाराज, बांसुरी स्वराजः, दिलीप होइकिया, डॉक्टर महेश शर्मा हम लोकसभाया सदस्यत्वेन निर्वाचितः निश्चयेन परमेश्वरस्य नाम्ना शपे यदहं विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठां च धारयिष्ये। अहं भारतस्य प्रभुताम् अखण्डतां च रक्षिष्यामि तथा यत् पदं ग्रहीतुमहम् उद्युक्तोऽस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वाक्ष्यामि। जयतु भारतम, जयतु संस्कृतम। साम्प्रतं लोकसभायाः उपसभापतिपदस्य निर्वाचनविषये प्रशासनविपक्षगतायाः असहमतेः क्रमे संसदीयपरम्पराणाम् उद्धरणपुरस्सरं विपक्षः उपसभापतिपदम् अभिलक्ष्य दृढः अस्ति। परन्तु ध्यातव्यतथ्यमात्रमेतत् यत् येषु अपि राज्येषु विपक्षिदलानि शासनरतानि सन्ति तत्र उपसभापतिपदं रिक्तं दृश्यमानमस्ति। आहुस्वित् तत्र शासनरतस्य एव दलस्य सभापतिः उपसभापतिः च स्तः। तद्यथा पश्चिमबङ्गाले पदद्वयमेव तृणमूल कांग्रेस् इत्यस्य एव अधीनं। ततः तमिलनाडुराज्ये अपि द्रविडमुनेत्र कड़गम इत्यस्य एव दलस्य अधिकारे पदद्वयम् एतदस्ति। कर्नाटक, पंजाब, हिमाचल प्रदेश इत्येतेषु त्रिषु राज्येषु अपि समा एव स्थितिः अस्ति। ततः केरल, दिल्ल्यादि क्षेत्रेषु अपि स्थितिः समा एव। तावत् तेलंगाना, झारखंड राज्ययोः उपसभापतिपदं तु रिक्तमेव त्यक्तमस्ति। हिमाचल प्रदेशस्य भाजपादलीयः प्रवक्ता महीन्द्र धर्माणी इत्यसौ तत्रत्यं मुख्यमन्त्रिणं सुखविन्दर सिंह सुक्खू इत्येतं प्रदेशस्य आर्थिक्यै अस्थिरतायै आक्षिप्तवान्। असौ उक्तवान् यत् प्रदेशप्रशासनम् आर्थिकदृशा कुप्रबन्धनम् अजनयत् येन हिमाचलप्रदेशः अधुना आर्थिकसङ्कटं सम्मुखीकरोति इति।
ऐषमः जून मासस्य 29 दिनाङ्कात् आरप्स्यमानाम् अमरनाथयात्राम् आलक्ष्य जम्मू-कश्मीर आरक्षिबलस्य सुरक्षाविभागेन जम्मू इत्यत्र अमरनाथ बेस कैम्प इति यात्रिशिबिरस्थानं परितः सुरक्षायाः सुदृढा व्यवस्था परिकल्पिता अस्ति। व्यवस्थायाः अन्तर्गतं सुरक्षाबलं जम्मू बेस कैम्प इत्यत्र अमरनाथयात्रायाः अभ्यासकार्यक्रमं समयोजयत्। एतस्मिन् च अवसरे जम्मू संभागीयम् आयुक्तम् उपायुक्तं च समेत्य विभिन्नाः वरिष्ठाधिकारिणः सुरक्षाव्यवस्थां निरीक्षितवन्तः। यात्रासमयम् आलक्ष्य समीपवर्ति सीमसु सुरक्षाव्यवस्था वर्धिता अस्ति। QRT इति सेनायाः आपत्प्रतिक्रियाबलं सक्रियं कृतमस्ति। तीर्थयात्राम् इमां दुर्घटनारहितां कर्तुं सर्वविधाः सुरक्षोपायाः क्रियमाणाः सन्ति। अवधेयास्पदमेतत् यत् वार्षिकः अमरनाथयात्राक्रमः एषः ऑगस्ट मासस्य 19 दिनाङ्के सम्पन्नः भविष्यति इति। दक्षिण पश्चिम प्रावृट् देशस्य अवशिष्टं भागं प्रति सततं वर्धमाना अस्ति। प्रावृट् एतावता गुजरात मध्यप्रदेशयोः कतिपयेषु भागेषु अग्रसरा अस्ति। दक्षिणपूर्ववर्तिनः राजस्थानस्य कतिपयभागेषु अथ पश्चिमोत्तरप्रदेशस्य दक्षिणभागे अपि प्रावृषा प्रवेशः कृतः अस्ति। तत्रैव देशस्य कतिपयेषु स्थानेषु अतिवृष्टिः जायमाना। ऋतुविज्ञानविभागेन आगामि 5 दिनेभ्यः केषुचित् स्थानेषु अतिवृष्टिः केषुचिच्च अत्यधिकवृष्टेः संभावना प्रकाशिता अस्ति। अन्ताराष्ट्रीय क्रिकेट परिषदः 20x20 विश्वचषक प्रतियोगितायाम् अधुना उपान्त्यचक्रस्य प्रथमस्पर्धायाम् अफगानिस्तानदलं दक्षिणाफ्रिकादलं सम्मुखीकरोति। साम्प्रतं पूर्वं क्रीडता अफगानिस्तानदलेन लक्ष्यं स्थाप्येत, ततः प्रदत्तलक्ष्यसुरक्षणार्थं सर्वात्मना एतद्दलं संलग्नं स्यात्। कन्दुकक्षेपणक्रमे यतः दलस्य एतस्य क्रीडकाः निपुणाः, तावद् अद्यतनविजयेन सह यदपि दलं निर्णायके द्वन्द्वे प्रवेशं प्राप्नुयात्, तत् विश्वचषकप्रतियोगितां जेतुं सर्वथा संलग्नं स्यात्। तत्रैव अन्ताराष्ट्रीय क्रिकेट परिषदः 20x20 विश्वचषकप्रतियोगितायाम् उपान्त्यचक्रस्य द्वितीयस्पर्धायां भारतदलं इंग्लैण्डदलम् अद्य एव सायं सम्मुखीकुर्यात्। यद्यपि वृष्टेः सम्भावना अस्ति, तथापि क्रीडा एषा सायङ्कालार्थं संकल्पिता इति अवधेयास्पदम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।